ओम श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिर्हृदिवं दोष्टूयमानोऽप्यगुणो विभुर्विजयते तरां पूर्वार्धे कथितास्तुत्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र भ्वादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 37 पाठः गतपाठः प्रवृत्तः। अस्मिन् 37 पाठे तत्र सर्वादौ अस्माभिः आम् प्रत्ययवत् क्रियोऽनुप्रयोगस्य इति सूत्रं पठितम्। अस्य सूत्रस्य अर्थकरणाय आम् प्रत्ययः इत्यत्र कीदृशः बहुव्रीहिः भवति इत्येतस्य विषयस्य स्पष्टता प्राप्ता। तत्र आम् प्रत्ययः यस्मात् नाम आम् इति प्रत्ययः यस्मात् सः आम् प्रत्ययः भवति तत्र उक्तम् इति अतद्गुणसंविज्ञानः बहुव्रीहिः अत्र भवति इति। ततः तत्र अतद्गुणसंविज्ञानः बहुव्रीहिः इत्यस्य अर्थः अपि नाम विग्रहपूर्वकम् अर्थोऽपि दृष्टः। अन्यपदार्थस्य गुणाः विशेषणानि वर्तिपदार्थरूपाणि तेषां संविज्ञानं क्रियान्वयितया ज्ञानं न विद्यते यस्य बहुव्रीहेः सः अतद्गुणसंविज्ञानः बहुव्रीहिः भवति इति तत्र अस्माभिः पठितं। यथा चित्रगुम् आनय इत्यादिषु पठ्यते तथा। एवञ्च प्रकृते अतद्गुणसंविज्ञानबहुव्रीहिः अस्ति इति कृत्वा आम् प्रत्ययः इत्यनेन आम् यस्मात् धातोः विहितः भवति सः धातुविशेषः एव अत्र परिगण्यते इति। यथा एधाम् इत्यत्र आम् प्रत्ययः वर्तते एध् इति धातुः। ततः सूत्रार्थः अस्माभिः दृष्टः इति आम् प्रकृत्या तुल्यम् अनुप्रयुज्यमानात् क्रियः आत्मनेपदं स्यात् इति। आम् अत्र एकं विस्मृतवान्। क्रिञ्चानुप्रयुज्यते लिटि इति सूत्रसम्बद्धः अपि किञ्चित् विशेषः यः अवशिष्टः आसीत् सः अपि अस्माभिः गतपाठे पठितः। नाम क्रियस्तु क्रियाफले परगामिनि परस्मैपदे प्राप्ते इति तत्र अन्ते उक्तम् इति। एतदर्थं नाम आम् प्रत्ययवत् इति सूत्रस्य आरम्भार्थमिदमुक्तं। ततः पूर्वं व्याख्यायां तत्र भाष्यस्य किञ्चित् प्रामाण्यम् उक्तं। नाम अतएव गृहस्थीनां ग्रहणमिति भाष्यं सङ्गच्छते इति तावदेव। वस्तुतः गतपाठे प्राधान्येन तु आम् प्रत्ययवत् क्रियोऽनुप्रयोगस्य इत्यत्र एव चर्चा कृता अस्माभिः। अस्तु, तर्हि तत्र सूत्रार्थः इत्थम् अस्माभिः लक्षितः। आम् प्रकृत्या तुल्यम् अनुप्रयुज्यमानात् क्रियः आत्मनेपदं स्यात् इति अर्थः दृष्टः। एवं खलु। अपि च तत्र ज्ञातं यत् एधां कृ एतस्मात् यः परतः लिट् वर्तते तस्य स्थाने आत्मनेपदसंज्ञकः एव लादेशः भवति। परस्मैपदसंज्ञकः लादेशस्तु न भवति। यद्यपि क्रिय इति धातुः उभयपदी अपि भवति इति। सम्यक्। तत्र एतावत् पठित्वा तदनन्तरं पुनः केचन पक्षाः व्याख्यायां ये उत्थापिताः ते अस्माभिः पठिताः। तत्र गतपाठस्य अन्ते याः पङ्क्तयः आसन् ताः पुनः वयम् अत्र पूर्वपक्षत्वेन पठन्तः स्मरन्तः अग्रे सिद्धान्ते प्रवेक्ष्यामः अथवा अद्यतनपाठे प्रवेक्ष्यामः। तत्रोक्तं ननु इन्दाञ्चकार इत्यादौ मास्तु अनेन सूत्रेण परगामिनि क्रियाफले आत्मनेपदम् इति।
आत्मगामिनी तु क्रियाफले स्वरितञ्इतः इति आत्मनेपदं दुर्वारम्। एवं खलु नाम क्रियसहितस्य कस्य इन्दान् कृ यतोहि कृ धातुः तत्र ञित् अपि अस्ति, ञित् अस्ति, अतः स्वरितञ्इतः कृतभिप्रायक्रियाफले इत्यनेन तत्र आत्मनेपदं स्यात्। इन्दान् चक्रे इत्यपि एकं रूपं स्यात्, तत्तु अनिष्टम्। कथयति अस्य सूत्रस्य एधाञ्चक्रे इत्यादौ परगामिनी क्रियाफले आत्मनेपदस्य अप्राप्तस्य विधाने एव समर्थतया आत्मगामिनी क्रियाफले स्वरितञ्इतः इति प्राप्तस्य आत्मनेपदस्य निवारणे एवं किल सामर्थ्याभावात्। एवं खलु अस्य सूत्रस्य नाम कस्य सूत्रस्य आम् प्रत्ययवत् क्रियोणो प्रयोगस्य एधाञ्चक्र इत्यादौ पुनः पङ्क्तिं पश्यन्नस्मि, पुनः अवधानं कुर्मः। तत्र एधाञ्चक्र इत्यादौ एधाञ्चक्रे इत्यादिषु प्रयोगेषु परगामिनी क्रियाफले यतो ञित् वर्तते धातुः, एवं खलु आत्मनेपदस्य अप्राप्तस्य नाम परगामिनी क्रियाफले अपि आत्मनेपदमेव अपेक्षितं, परस्मैपदं नापेक्षितं। विधाने एव समर्थतया नाम तत्रैव विधानार्थम् अस्य सामर्थ्यं वर्तते। आत्मगामिनी क्रियाफले स्वरितञ्इतः इति प्राप्तस्य नाम आत्मगामिनी क्रियाफले स्वरितञ्इतः कर्तृभिप्राये क्रियाफले इति प्राप्तस्य आत्मनेपदस्य निवारणे एतेन प्राप्यते आत्मनेपदं यत्र इन्दान् कृ इत्यादिषु तस्य निवारणे तु सामर्थ्याभावः वर्तते, नाम सामर्थ्यस्य अभावः वर्तते, सामर्थ्यं नास्ति। अतः किं कर्तव्यम्? अतः अत्र विशेषेण सूत्रार्थः वक्तव्यः। सामर्थ्यम् अस्ति एव, परन्तु सामर्थ्यं कथं? तत्र काचित् युक्तिः इतोपि आश्रयणीया स्यात् इत्युच्यते। एवं खलु इत्यत आह नाम अतः कथयति। किं कथयति? इहेति मूले पश्यामः। इह पूर्ववत् इत्यनुवर्त्य वाक्यभेदेन सम्बध्यते इति। एवं खलु इह नाम कथयति आम् प्रत्ययवत् क्रियोऽनुप्रयोगस्य इति सूत्रे इति सूत्रम् इह शब्देन विवक्षितं ग्रन्थकारेण मूले। पूर्ववत्सनः तत्र इतः पूर्वं सूत्रं पठ्यते अष्टाध्याय्यां पूर्ववत्सनः इतः प्राक्तनसूत्रेषु कथयति इति पूर्वसूत्रात् नाम पूर्वं यत् सूत्रं वर्तते तस्मात् पूर्ववत् इत्यनुवर्त्य नाम पूर्ववत् इति यत् पदं वर्तते तस्य अनुवृत्तिः अत्र गृह्यते, स्वीक्रियते। तस्य अनुवृत्तिं स्वीकृत्य आम् प्रत्ययवत् क्रियोऽनुप्रयोगस्य इत्येकं वाक्यम्। आम् प्रत्ययवत् क्रियः अनुप्रयोगस्य नाम क्रियधातोः यः अनुप्रयोगः कृतः वर्तते तस्यापि आम् प्रत्ययवदेव नाम अग्रे लादेशः भविष्यति इति भावः। इत्येकं वाक्यं कथयति पूर्ववत् क्रियः अनुप्रयोगस्य इति अन्यत् वाक्यम् इति वाक्यद्वयं सम्पाद्यम् इति। एवं खलु पूर्ववत् नाम पूर्वं यः धातुः तत्र प्रयुक्तः वर्तते तद्वत् क्रियः अनुप्रयोगस्य नाम यस्मात् धातोः क्रियः अनुप्रयोगः कृतः वर्तते। यदि तत् परस्मैपदे नाम आम् प्रकृतिः धातुः परस्मैपदे अस्ति तर्हि कृ धातुः अपि परस्मैपदसंज्ञकः प्रत्ययः एव। आम् प्रकृतिः धातुः यदि एध इत्यादिः आत्मनेपदी वर्तते तर्हि कृ इति धातुः अपि आत्मनेपदी एव इति अयम् अर्थः पूर्ववत् इति अनुवृत्त्या अत्र स्वीक्रियते इति भावः। एवं खलु कथयति तत्र पूर्ववदिति द्वितीयान्तादवतिः इति।
क्षन्तव्यः तृतीयान्ताद् वतिः नाम पूर्वेण इति किमपि तृतीयान्तं भवति तस्मात् वतिप्रत्ययः क्रियते कथयति पूर्वेण पूर्वप्रयुक्तेन एधादिधातुना तुल्यम् इत्यर्थः नाम अनुप्रयुक्तः यः कृधातोः तस्मात् धातोः अपि पूर्वं यः धातुः तत्र प्रयुज्यते एधादिः कश्चन धातुः तेन धातुना तुल्यम् इति इति अर्थः तत्र उच्यते कथयति तत्र वाक्यद्वयस्य समानार्थकत्वे वैयार्थ्यात् द्वितीयं वाक्यं नियमार्थं सम्पद्यते किं भोः वाक्यद्वये यदि सूक्ष्मतया पश्यामः कोऽपि अर्थः अस्ति वा कोऽपि नैव कोऽपि अर्थभेदः अस्ति वा एवं खलु एकं वाक्यं तत्र नाम पूर्वेण प्रयुक्तेन एधादिधातुना तुल्यम् इत्यर्थः एवं खलु प्रथमं वाक्यं किं तत्र सम्पादितं पूर्ववत् इत्यनुवृत्य इत्यतः अनन्तरं पश्यन्तु आम् प्रत्ययवत् क्रियोनुप्रयोगस्य इति एकं वाक्यं द्वितीयं किं सम्पादितं पूर्ववत् क्रियः अनुप्रयोगस्य पूर्ववत् क्रियः अनुप्रयोगस्य इति च अन्यद् वाक्यम् अत्र कृतम् एतद्वाक्यद्वयविषये उच्यमानं वर्तते वाक्यद्वयस्य समानार्थकत्वे नाम समानार्थकत्वम् अस्ति खलु वैयर्थ्यात् नाम वैयर्थ्यं भवति तर्हि द्वितीयं वाक्यं नियमार्थं सम्पद्यते नाम द्वितीयं यद्वाक्यं वर्तते तद्वाक्यं नियमार्थमत्र सम्पन्नं भवति अथवा नियमः अत्र उच्यते कथयति पूर्ववदेव आत्मनेपदं न तु तद्विपरीतम् इति नियमः अत्र सम्पद्यते पूर्वदित्यस्य ग्रहणेन नाम तर्हि सूत्रे यः अर्थः उक्तः आम् प्रकृत्या तुल्यम् अनुप्रयुज्यमानात् क्रियः आत्मनेपदं स्यात् इति पूर्णः अर्थः नास्ति अस्य सूत्रस्य इति अवधानं कुर्वन्तु अस्य सूत्रस्य समग्रः अर्थः तु अयम् अस्ति क्रियधातुः यस्मात् आम् प्रकृतिकात् धातोः नाम यस्मात् आमन्तात् क्रियधातुः अत्र अनुप्रयुक्तः वर्तते तद् आमन्तं यद् वर्तते तत्र आमः या प्रकृतिः वर्तते नाम यः धातुः वर्तते सः धातुः यदि आत्मनेपदी धातुः वर्तते तर्हि अनुप्रयुक्तात् कृधातोः अपि आत्मनेपदसंज्ञकः प्रत्ययः सः धातुः यदि परस्मैपदसंज्ञकः वर्तते तर्हि अनुप्रयुक्तात् कृधातोः अपि परस्मैपदसंज्ञकः प्रत्ययः एव एवं खलु कथयति एवञ्च पूर्ववाक्येन एधाञ्चक्रे इत्यादौ तदेव स्पष्टरूपेण कथयन्नस्ति एवञ्च पूर्ववाक्येन एधाञ्चक्रे इत्यादौ क्रियः परगामिन्यपि क्रियाफले आत्मनेपदविधिः एवं खलु यतोहि एतद्धातुः तत्र आत्मनेपदी वर्तते अतः क्रियधातुः यद्यपि इञित् वर्तते तथापि स्वरितञ्ञितः कर्तृभिप्राये क्रियाफले इत्यनेन परगामिनि क्रियाफले अत्र परस्मैपदत्वं भवति इति न परगामिन्यपि क्रियाफले आत्मनेपदविधिः भवति आत्मनेपदविधिरेव भवति आत्मनेपदसंज्ञकः प्रत्ययः आत्मनेपदसंज्ञकः एव अत्र लादेशत्वेन लभ्यते एवं खलु अग्रे उच्यते द्वितीयवाक्येन तु इन्दाञ्चकार इत्यादौ कर्तृगामिनि क्रियाफले स्वरितञ्ञितः इति आत्मनेपदस्य निवृत्तिः फलति एवं खलु तत्र इन्दाञ्चकार इति नाम आम् प्रकृतिः धातुः यः वर्तते सः धातुः तत्र परस्मैपदी धातुः वर्तते इति कृत्वा अनुप्रयुक्तात् क्रियः धातोः लिटः स्थाने परस्मैपदसंज्ञकः एव प्रत्ययः न तु आत्मनेपदसंज्ञकः प्रत्ययः इति आत्मनेपदसंज्ञकस्य तत्र निवृत्तिः भवति इति तदाह तेनेति मूले पश्यन्तु तेन नाम केन द्वितीयवाक्यत्वेन इत्यर्थः द्वितीयवाक्यमत्र किं सम्पादितम्
नाम पूर्ववत् क्रियः अनुप्रयोगस्य नाम आम् प्रकृतिकः यः धातुः सः यत्संज्ञकं लादेशम् अर्हति तत्संज्ञकं लादेशम् एव अनुप्रयुक्तात् कृधातोः विहितस्य लिटः स्थाने भविष्यति इति भावः। इदमेव अत्र आहत्य सर्वमपि पूर्ववत् इति अनुवृत्त्या अयमेव अत्र मुख्यतया अर्थः प्राप्तः भवति। यत्किमपि एतावता श्रुतं शब्दान्तरैः उक्तं तस्य अयमेव अभिप्रायः। आम् यस्मात् धातोः विहितः सः धातुः यदि आत्मनेपदी तर्हि प्रयुक्तात् कृ धातोः अपि आत्मनेपदसंज्ञकः प्रत्ययः एव भविष्यति। आम् यस्मात् धातोः विहितः सः धातुः यदि परस्मैपदी तर्हि अनुप्रयुक्तात् धातोः परस्मैपदसंज्ञकः एव नाम अनुप्रयुक्तात् कृ धातोः परस्मैपदसंज्ञकः एव भविष्यति। इदं सर्वमपि किमर्थं निर्णेतुम् आपतितं यतोहि कृ धातुः उभयपदी वर्तते ङित्वात्। एवं किल इत्यस्ति विषयः। अन्यथा अनिष्टानि रूपाणि लप्स्यन्ते। एधान् बभु एधान् चकार इत्यादीनि अपि लप्स्यन्ते। इन्दान् चक्रे इत्यादीनि अपि अनिष्टानि रूपाणि लप्स्यन्ते। अपेक्षितं तु एधान् चक्रे इत्यादीनि एव अथवा अपेक्षितानि च इन्दान् चकार इत्यादीनि एव। अतः सर्वविधापि व्यवस्था तत्र भवतु इति एतदर्थं विचिन्त्य तत्र आम् प्रत्ययवदक्रियोनप्रयोगस्य इति उक्तं वर्तते इति भावः। एवं खलु कथयति व्याख्याता तेनेति द्वितीयवाक्येन इत्यर्थः। ततः अपि कथयति न तिङिति न आत्मनेपदमित्यर्थः। मूले उक्तं खलु तेन कर्तृके विफरे तिङ् इति न तङ् इति किल न तङ् इति क्षन्तव्यः। तेन कर्तृकेऽपि फले इन्दाञ्चकार इत्यादौ न तङ् इति। तङ् नाम आत्मनेपदम् इति इत्यर्थः। नाम आत्मनेपदसंज्ञकः प्रत्ययः इन्दाञ्चकार इत्यत्र न भवति। एवं खलु कुतः नाम यां यस्मात् विहितः सः धातुः परस्मैपदी अस्ति इति परमैश्वर्ये इति। एवं खलु अतः एवम् अयं विषयः अयम् अर्थः अत्र जागरूकतया द्रष्टव्यः। अग्रेपि किमपि कथयन्नस्ति पश्यामः। आम् अग्रे अग्रिमां प्रक्रियां वदिष्यति परन्तु आम् प्रत्ययवदक्रियोनिप्रयोगस्य इति सर्वत्र अग्रे स्मर्तव्यम्। आम् एकः विषयः यः प्रायः मया विगतपाठे अथवा तथोपि गतपाठे आरब्धः आसीत् तद्विषये एतावता न श्रुतम् अग्रे श्रूयेत। आम् प्रकृतिकः यः धातुः अस्ति सः धातुः यदि उभयपदी अस्ति तर्हि यद्यपि सद्यः मया तादृशः धातुः न स्मर्यमाणः वर्तते तथापि कदाचित् अग्रे यदि उपस्थितः भविष्यति तदा द्रक्ष्यामः। नाम आम् प्रकृतिकः धातुः नाम आम् यस्मात् विधीयते सः धातुः तत्र नाम आत्मनेपदी अपि भवेत् परस्मैपदी अपि भवेत्। आत्मनेपदी अपि अस्ति अपि च परस्मैपदी अपि अस्ति तर्हि तु अनुप्रयुक्तात् क्रियाधातोः अपि तत्र आत्मनेपदसंज्ञकः प्रत्ययो अपि भवितुमर्हति परस्मैपदसंज्ञकः प्रत्ययः अपि भवितुम् अर्हेत एव इति अहं चिन्तयामि। विशेषस्तु अग्रे यदि क्वचित् स्यात् उपलब्धः तर्हि अग्रे एव द्रक्ष्यामः। एवं किल अपि च एतत् सिद्धान्तपूर्वकतया अस्य पाठस्य 38 नाम अस्य प्रकरणस्य 38 पाठस्यापि आरम्भः जातः वर्तते इत्यपि वयं जानीमः एव। भवतु अग्रे कथयति किं कथयति इति चेत् द्वितीयवाक्येन इत्यर्थः इति दृष्टं न द्वितीयं वाक्यं यत् तत्र सूत्रार्थत्वेन लब्धं
तेन इदं सम्पादितम् अभूत्। अग्रे उच्यते न आत्मनेपदमित्यर्थः। न तङ् इत्यस्य आत्मनेपदसंज्ञा भवति खलु, अतः प्रकृते अपि आत्मनेपदसंज्ञा न भवति इति। अग्रे उच्यते एवञ्च अनुप्रयुज्यमानात् क्रियः लिटः तिङि प्रथमैकवचने प्रथमपुरुषैकवचने तादेशे एधाङ्कृ इति स्थिते। नाम अग्रिमः विषयः अत्र उच्यमानः वर्तते इदानीम्। एवञ्च अनुप्रयुज्यमानात् क्रियः लिटः तङि नाम एधां कृ लिट् एधां कृ ता प्रथमपुरुष एकवचने तादेशे नाम तदेव लस्य तादेशः भवति एधां कृ ते इति स्थिते। नाम एधां कृ ता इति अत्र स्थितिः लभ्यते। अस्मिन् विषये अस्यां स्थितौ अग्रिमं कार्यम् अत्र उच्यमानं वर्तते। तच्च अस्ति इदं नाम प्रकृते सूत्रम् एव अग्रे एकम् आरभ्यमाणं वर्तते। तद् अधुना पठ्यते। उच्यते लिटस्तधयोरेशिरेच् इत्यस्ति। तत्र लिटः इति एकं पदं भवति। पदमिदं तत्र षष्ठीविभक्तेः एकवचनान्तं भवति। ततः तधयोः इति द्वितीयं पदं भवति। एवं खलु, प्रकृते अपि षष्ठीविभक्तिः भवति। षष्ठीविभक्तेः द्विवचनं भवति। एषिरेच् इति प्रथमाविभक्तेः एकवचनान्तं पदं भवति। आहत्य त्रीणि पदानि अत्र सूत्रे भवन्ति। तत्र कथयति व्याख्याता ननु लिटस्तझयोरिशिरिज् लिटस्तझयोरिशिरिज् इत्येव अस्तु। अस्तु, अयं विषयः अग्रिमः। आदौ तावत् अत्र विग्रहं कुर्मः। एशिरेच् इति अस्ति खलु, समस्तपदम् एकं। तझयो इत्यपि अस्ति। तर्हि तश्च झश्च तझौ तयोः तझयोः इत्येवं रीत्या अत्र विग्रहः ज्ञेयः। एश्च इरेच च एशिरेच् समाहारद्वन्द्वः स्वीक्रियते तावदेव। एश्च इरेच् एशिरेच् एवं किल। ततः तत्र किं किम् अत्र अनुवर्तते इति द्रष्टव्यम्। इति चेत् अनुवृत्तेः अत्र अपेक्षा नास्ति, सर्वं सूत्रे एव सन्निहितं वर्तते। अस्तु, तत्र सूत्रार्थः द्रष्टव्यः मूले। लिडादेशयोः तझयोः नाम लिटः स्थाने यः आदेशत्वेन विधीयते ता इति, यश्च झ इति, एवं किल। तस्य स्थाने त इत्यस्य स्थाने झ इत्यस्य च स्थाने एष् इरेच् एतौ स्तः इति सूत्रार्थः वर्तते। एवं किल। नाम त इति अस्ति यदि तस्य स्थाने एष् इति आदेशः भवति, अयं षित् भवति। झ इति यदि अस्ति तर्हि अस्य स्थाने इरेच् इति आदेशः भवति। इरेच् इत्यस्य इरे अवशिष्यते, एष् इत्यस्य ए इति अवशिष्यते। सम्यक्। अत्र व्याख्याता कथयन् अस्ति, पश्यन्तु। ननु लिटः तझयोः इषि इर्च् इत्येव अस्तु। किमस्तु नाम वस्तुतः आदेशः कः उक्तः? एष् इति आदेशः उक्तः। तत्र इरिच् इति
भवतु इति कथयन्नस्ति, परन्तु आदेशः वस्तुतः कः उक्तः? इरेच् इत्युक्तः। अयं चिदादेशः अस्य इरे इति अवशिष्यते इत्युक्तमेव। व्याख्याता कथयन्नस्ति अथवा पूर्वपक्षी कथयन्नस्ति यत् एष् इति मास्तु, इष् इति भवतु। इष् ह्रस्वः इकारः, तत्र च षकारः अनुबन्धः। एवम् इरेच् इति आदेशः मास्तु, इरिच् इति आदेशः भवतु। रेफात् परतः ह्रस्वः इकारः इति भवतु इति उच्यते। कथयति आदेशयोः एकारोच्चारणं व्यर्थम् इति। नाम एष् इति आदेशः तत्र एकारोच्चारणं यत् कृतं तद् व्यर्थम्। इरेच् इत्यत्र रेफात् परतः यद् उच्चारणं कृतम् ए इति तदपि व्यर्थं, तस्य प्रयोजनं नास्ति। एवं किल? कथयति टित आत्मनेपदानाम् इत्यनेन एव सिद्धेः। यतोहि तास्थाने इष् इति आदेशं कुर्मः, तस्य इ इति अवशिष्यते, तस्य ए रूपेण एव अपेक्षा अस्ति खलु, तत्तु टितात्मनेपदानां टेरे इत्यनेन एत्वं भविष्यत्येव। एवमेव क्व एधाञ्चक्रे इत्यत्र बहुवचने एधाञ्चक्रिरे इति खलु अपेक्षितम्, इरे इति खलु अपेक्षितं। तत्र इरिच् इत्येव उच्यतां, चकारस्य इति संज्ञायाम् इरि इति भवति। तत्र इरि इत्यत्र रेफात् परतः यः विद्यमानः इकारः, तस्य स्थाने, तस्य इकारस्य स्थाने एत्वं भविष्यति खलु टित आत्मनेपदानां टेरे इत्यनेन। एवं किल? अतः एकारोच्चारणं व्यर्थमेव सूत्रकारेण कृतं वर्तते इति भावः। तत्र उच्यते एकारोच्चारणं ज्ञापकम् इति मूले उक्तं खलु। किं ज्ञापकं? तङादेशानां टेरेत्वं न इति। एवं खलु टितात्मनेपदानां टेरे, टेः एत्वम् उच्यते खलु। तर्हि तङादेशाः ये सन्ति, नाम तङ् इत्यस्य स्थाने ये आदेशाः सन्ति केचन, तेषां टेः एत्वं न भवति इति। एकारोच्चारणसामर्थ्यात् अयं सिद्धान्तः अत्र ज्ञातो भवति इत्यर्थः। एवं खलु? न किमर्थम् अयं सिद्धान्तः अपेक्षितः? अयं सिद्धान्तः यः अत्र ज्ञापितः भवति, अयं सिद्धान्तः अपेक्षितः कुतः? तदर्थं कथयति ज्ञापनस्य फलमाह इति कथयति। तेन डारौ रसान्नेति। डारौ रस् एते ये आदेशाः, यथा परस्मैपदे तिप्तस्झि एतस्य स्थाने एते भवन्ति, तद् आत्मनेपदे अपि एते आदेशाः भवन्ति एव खलु। त आताञ्झ एतेषां स्थाने अपि एते आदेशाः भवन्ति। तर्हि एतेषां यः टिभागः तस्य एत्वं न भवति। कुत्र? नाम क्व? एधिता एधितारौ एधितारः इत्यादिषु। अन्यथा एधिते इति स्यात् प्रथमाविभक्तेः एकवचने। द्विवचने अपि एधितारे इति स्यात्, एधितारौ इति न स्यात्। बहुवचने च एधितारे इत्येव स्यात्। अनिष्टं च तद्रूपं लब्धं स्यात्, यत्तु नापेक्षितम्। एवं खलु? तर्हि इत्थम् अत्र ज्ञाप्यते। सम्यक्। इति तु दीक्षितस्य मतं। व्याख्याता कथयति वस्तुतस्तु परत्वात् एत्वे कृते पुनः प्रसङ्गविज्ञानेन डादिषु कृतेषु लक्ष्ये लक्षणस्य इति न्यायात् एत्वं नेति लुटः प्रथमस्य डारौ रसः इति सूत्रे भाष्ये स्पष्टं। तत्र अन्या एव युक्तिः अस्ति। एवं खलु? नाम परत्वात् एत्वे कृते, नाम परत्वात् आदौ एत्वं भविष्यति। क्व?
तत्र त आतां झ एते ये सन्ति खलु एतेषाम् आदौ एत्वं भवतु एवं खलु पुनः प्रसङ्गविज्ञानेन डादिषु कृतेषु पुनः प्रसङ्गविज्ञानात् सिद्धम् नाम अत्र त आताञ्झ एतेषां तत्र एत्वानन्तरं तत्र डादिषु कृतेषु नाम डादयः विधीयन्ते सम्यक् डादिषु कृतेषु लक्ष्ये लक्षणस्य नाम लक्ष्ये लक्षणस्य सहृदैव प्रवृत्तिः नाम एकवारमेव एत्वम् अत्र भविष्यति पुनः एत्वं न भविष्यति नाम नाम आदौ परत्वात् आदौ अत्र एत्वमेव विधेयं नाम त आताञ्झ लुटि आदौ परत्वात् एत्वमेव विधेयं वा न वा एत्वविधानानन्तरं नाम एत्वसहितानां ते आते झे एतेषां स्थाने नाम कृतैत्वानां स्थाने डा रौ रस् इति आदेशाः भवन्तु तदनन्तरं पुनः तत्र लक्ष्ये लक्षणस्य सहृदैव प्रवृत्तिः इति न्यायात् पुनः तत्र एत्वं नैव प्रवर्त्स्यति एवं खलु तदेव लक्ष्ये लक्षणस्य सकृदैव प्रवृत्तिः इति न्यायात् नाम प्रकृते एत्वविधानम् अत्र सकृदैव प्रवृत्तं भविष्यति पुनः डादेशानन्तरं पुनः तस्य प्रवृत्तिः न भविष्यति अतः एत्वं पुनः न भविष्यति नाम डादेशानन्तरं डाद्यादेशानन्तरं पुनः एत्वं न भविष्यति इति स्वयं लुटः प्रथमस्य डारौ रसः इत्यत्र सूत्रभाष्ये महर्षिणा उक्तं वर्तते एवं खलु अतः प्रकृते दीक्षितस्य मतं तथा आदरभाक्त्वं न भजते कुतः यतोहि भाष्यप्रकारान्तरेण तत्र तङादेशानाम् एत्वस्य निवृत्तिः उक्ता वर्तते इति भावः तथापि दीक्षितस्य मतं यद् वर्तते तदपि अस्माभिः ज्ञातव्यं ज्ञेयं च एवं खलु भवतु नाम एतेन इदमपि ज्ञातं भवति भाष्यं कियद् उल्लङ्घ्य प्रवर्तते ग्रन्थकारः कियद् उल्लङ्घ्य प्रवर्तते इत्यत्र तु नागेशः अनुसन्धेयः सः सम्यक्तया मुनित्रयसिद्धान्तात् विरुद्धम् अथवा अतिरिक्तं यत् दीक्षितेन उक्तं भवति तस्य अनावरणं करोति भवतु परन्तु एकः विषयः अस्ति अत्र वस्तुतस्तु नाम पङ्क्तिः या उक्ता व्याख्यात्र वस्तुतस्तु परत्वात् एत्वे कृते पुनः प्रसङ्गविज्ञानेन किं साध्यते ओहो नाम पुनः प्रसङ्गविज्ञानात् इति न भवति अत्र इत्येव कुतः लक्ष्ये लक्षणस्य सहृदैव प्रवृत्तिः इति नाम पुनः एत्वं कर्तुं कोऽपि गच्छति यदि डादेशविधानानन्तरं तन्न भवति इति भाष्ये तथा उक्तत्वात् इति भावः सम्यक् अस्तु मूले कथयति कृ ए इति स्थिते न कृ ए इति स्थितिः नाम का स्थितिः एषा समग्रस्थितिः नास्ति एषा नाम एधां कृ ए इति स्थितिः यतोहि कृ इत्यस्य तु अनुप्रयोगः खलु कृतः वर्तते अतः एधां कृ ए इति अत्र स्थितिः अस्माभिः परिगणनीया सम्यक् कथयति कृ ए इति स्थिते व्याख्याता कथयति तकाराकारसङ्घातस्य एकारः शित्वात् सर्वादेशः इति भावः एवं किल तकाराकारसङ्घातरूपः यः त इति प्रत्ययः वर्तते तस्य स्थाने ए इति शित्वात् नाम शित् वर्तते अनेकार्चित् सर्वस्य एवं खलु
तस्य सर्वादेशः भवति इति भावः। अतः एधान् च कृ ए इति स्थितिः लभ्यते इति अर्थः। अपि च दीक्षितेन यदुक्तं खलु एकारोच्चारणं ज्ञापकं तङादेशानां टेरेत्वन्न इति, तेन यद्यपि अस्ति सूत्रकारस्य समर्थनमेव। भाष्ये यथा स्पष्टता उक्ता अथवा एत्वं यथा निवारितमस्ति भाष्ये, तया रीत्या सूत्रस्य नाम एष् इरेच् इत्यत्र एत्वग्रहणं व्यर्थं भवति। भाष्ये उक्तेन उपायेन सूत्रे विद्यमानं नाम एष् इरेच् इत्यत्र एत्वग्रहणं व्यर्थं भवति। तथा चेत् इष् इरिच् इत्येव वक्तव्यम्। अतः दीक्षितेनापि स्वपक्षात् सूत्रकारस्य समर्थनं कुर्वता युक्तिः या दर्शिता सा युक्तिः यद्यपि भाष्ये अनुक्ता स्यात् तथापि सूत्रकारस्य समर्थनाय प्राबल्यं भजते। तथापि महाभाष्यस्य सिद्धान्तात् अतिरिच्य बहिः तु न गन्तुं शक्यते इत्यपि सत्यमेव। महाभाष्येण सूत्रं प्रत्याख्यातं चेत् तस्य प्रत्याख्यानमेव अस्माभिः प्रत्याख्यानपक्षः एव अस्माभिः स्वीक्रियते इत्येव। यथोत्तरं मुनीनां प्रामाण्यम् इति उक्तत्वात्। एवं खलु इदं च वचनं तत्र तत्र अस्माभिः पूर्वं मूले वा अन्यत्र वा श्रुतमेव वर्तते। अस्तु, यद्यपि अस्मिन् वचनेपि विप्रतिपत्तिः वर्तते प्राचीनानां नव्यानां च मध्ये, तद् विषयं कदाचित् पुनः यदि सः विषयः उपस्थितः स्यात् तर्हि चर्चयिष्यामः। भवतु नाम। आम्, तर्हि तत्र एधान् कृ ए इति स्थितिः लब्धा वर्तते। इदानीम् एधान् कृ ए इत्यवस्थायां सार्वधातुकार्धधातुकयोः इत्यनेन सूत्रेण गुणः प्राप्तः। कस्य? कृ इत्यत्र यः ऋ वर्णः वर्तते तस्य गुणः यदि स्यात् तर्हि स च रपरसन् प्रवर्तेत। एधान् चकर ए इति स्यात्। एवं किल? नाम अत्र द्वित्वादिकं सर्वम् अग्रे प्रवर्तनीयम् अस्ति, परन्तु कुतः नाम द्वित्वादिकं किं नाम तदेव लिटिधातोरनभ्यासस्य। कुतः? यतोहि लिटः अयं विषयः अतः। परन्तु प्रकृते गुणः आदौ प्राप्तः वर्तते। तस्य गुणस्य निवृत्तिः भवितुम् अर्हति यदि क्ङिति च इत्यस्य सूत्रस्य प्रवृत्तिः स्यात्। क्ङिति च इति सूत्रं पूर्वं पठितं खलु। क्ङिति च इत्यस्य सूत्रस्य प्रवृत्तिः भवितुम् अर्हति यदि एषः ए नाम तस्थाने एषादेशत्वेन लब्धः वर्तते ए, अथवा अयं ता गित् वा कित् वा ङित् वा स्यात्। परन्तु वयं पश्यन्तः स्मः अयं तु कित् गित् ङित् नास्ति। सार्वधातुकमपि इत्यनेनापि अस्य ङिद्वद्भावः नास्ति, यतोहि अयं लिट् वर्तते। लिटः तु आर्धधातुकसंज्ञा विहिता वर्तते। यद्यपि ङिद्वद्भावस्य अतिदेशः अथवा ङिद्वद्भावविधानम् अस्माभिः पूर्वं सार्वधातुकमपि इत्यत्र पठितं, परन्तु तस्यापि अत्र प्रवृत्तिः नास्ति। कुतः? यतोहि आर्धधातुकसंज्ञकः वर्तते एषः। कः? लिट्। लिट् च इत्यनेन आर्धधातुकत्वं पठितं खलु पूर्वम्। एवं किल? अतः तत्र प्रकृते विद्यमानः यः गुणः वर्तते, एवं खलु, तस्य निषेधः भवतु। तदर्थं किद्वद्भावार्थं सूत्रमग्रे आरभ्यते। परन्तु एकः विषयः इतोपि। यदि क्ङिति च इत्यस्य सूत्रस्य प्रवृत्तिः स्यात् तर्हि एधान् कृ ए इति स्यात्।
आं सत्यं सार्वधातुकमपि इत्यनेन ङितोद्भावः एव अत्र न भवति, ङितोद्भावः न भवति इति कृत्वा ङिति च इत्यस्य प्रवृत्तिः न भवति, सत्यम्। आं तर्हि अत्र किद्वद्भावः उच्यमानः वर्तते। किद्वद्भावार्थम् अत्र सूत्रम् अग्रे पठनीयं वर्तते अस्माभिः। तत् सूत्रम् अत्र उपादीयमानं वर्तते ग्रन्थकारेण। सूत्रञ्च इत्थं तत् असंयोगाल्लिट्कित् इति। सूत्रस्य पदच्छेदः ज्ञेयः। असंयोगात् इति प्रथमं पदं भवति पञ्चम्यन्तं, पञ्चमी विभक्तेः एकवचनान्तं। लिट् इति द्वितीयं पदं भवति प्रथमान्तं। कित् इति तृतीयं पदं भवति, इदमपि प्रथमान्तमेव। सम्यक्। तत्र असंयोगात् इत्यत्र विग्रहः ज्ञेयः। न संयोगः असंयोगः, तस्मात् असंयोगात्। समीचीनम्। ततः अपित् असंयोगात् लिट् कित् इत्येव अस्ति खलु। आम्, अपित् अत्र अपेक्षितं, तद् अनुवृत्त्या अत्र लभ्यते, तद् कथयन् अस्ति व्याख्याता। सार्वधातुकमपित् इत्यतस्तदनुवृत्तेरिति भावः। अपिदिति मूले उक्तं खलु सूत्रार्थकरणसमये। असंयोगात् परः अपित् लिट् कित् स्यात्। तर्हि तस्य अनुवर्तनं कुतः इति चेत् सार्वधातुकमपित् इत्यतः भवति इति भावः। अग्रे कथयति व्याख्याता, सार्वधातुकमपित् इति ङित्वं तु नात्र प्रवर्तते। कुतः? लिडादेशानाम् आर्धधातुकत्वात् इति बोध्यम्। अयं विषयः मया पूर्वमेव उक्तः, व्याख्यात्रापि अत्र स्पष्टीकृतः। अतः अस्माकम् अधिकस्पष्टता इतोपि अत्र अभूत्। अधिकस्पष्टतायै इदम् उपकारकमेव प्रवृत्तम् इति भावः। एवं किल? एवं तर्हि प्रकृते मूले सूत्रार्थः दृष्टः खलु। असंयोगात् परः अपित् लिट् कित् स्यात्। नाम अपित् लिट् नाम तदेव तङि एव अपित् लिट् दृश्यते। किञ्च परस्मैपदसंज्ञके लादेशे, परस्मैपदसंज्ञकेषु लादेशेष्वपि अपितः लिटः वर्तन्ते। तत्र तिपं सिपं मिपं च विधाय अन्ये ये वर्तन्ते षट्, तस् झि थस्थ वस्मस्, ते सर्वेपि अपितः एव वर्तन्ते। अतः तत्र तेषामपि कित्वम् एतेन बोध्यं। प्रयोजनं स्याद् वा न वा तद् अग्रे स्फुटीभविष्यति, परन्तु तेपि एतत् सूत्रेण कित्वं प्राप्नुवन्ति, किद्वद्भावं प्राप्नुवन्ति। परन्तु असंयोगात् परतः सः लिट् अपेक्षितः, सः अपित् लिट् अपेक्षितः इत्यपि अत्र स्मर्तव्यम्। एवं किल? तत्र अग्रे कथयति, कित्वस्य फलमाह। नाम किमर्थं कित्वं विहितम्? इदानीम् अस्माकं यदाञ्चक्र ए इत्यवस्थायां लिडादेशः यः लब्धः वर्तते, लिडादेशः आदौ त इति यत्र लब्धः वर्तते, तस्य एव अत्र कित्वं। तच्च कित्वम् ए इत्यत्रापि सङ्क्रान्तं भवत्येव। कथञ्चित् ए इत्यपि परम्परया लिडादेशभूत एव किल। एवं खलु। अतः कित्वं यद् वर्तते तस्य फलं नाम तस्य प्रयोजनम् आह। प्रयोजनं कथयति किम्? ङिति च इति निषेधात् सार्वधातुकार्धधातुकयोः इति गुणो न इत्युक्तं मूले। कित्वं
अत्र लब्धम् अतः सार्वधातुकार्धधातुकयोः इत्यनेन प्राप्यमाणः गुणः किङिति च इत्यनेन निषिध्यते, नाम तस्य निषेधः अत्र भवति, गुणः न भवति इत्यर्थः। एवं खलु। अतः एतावद् उक्त्वा ततः उच्यते द्वित्वादिति। मूले पश्यन्तु, द्वित्वात् परत्वात् ज्ञणि प्राप्ते इति। नाम प्रकृते द्वित्वविधायकं शास्त्रं किं? लिटिधातोरनभ्यासस्य कृ इत्यस्य द्वित्वं खलु विधेयं। किञ्च इको यणचि इति शास्त्रं किम् इति यणविधायकं शास्त्रं किम् इति चेत् इको यणचि इति वर्तते। लिटिधातोरनभ्यासस्य इति अष्टाध्याय्यां क्व इति चेत् प्रथमे एव पादे, तत्र नाम षष्ठाध्यायस्य प्रथमे एव पादे अष्टमं सूत्रं भवति। इको यणचि इति सूत्रं क्व इति चेत् सप्तसप्ततितमं सूत्रं भवति। किम्? इको यणचि इति। अतः द्वित्वात् परत्वात् नाम द्वित्वापेक्षया परत्वं वर्तते। कस्य? इको यणचि इत्यस्य। यणि प्राप्ते, यण अत्र प्राप्तः भवति। तथा चेत् एधाङ्क्रे इत्येव भविष्यति, द्वित्वं न भविष्यति। एवं खलु। तदेव व्याख्याता कथयन् अस्ति। कृ ए इति स्थिते, नाम एधान् कृ ए इति स्थिते लिटि धातोः लिटि परतः धातोः द्वित्वात् परत्वात् इको यणचि इति ऋकारस्य यणादेशे रेफे प्राप्ते सति इत्यर्थः। ऋवर्णस्य अत्र रेफः प्राप्तः भवति। एवं खलु। कथयति कृते तु यणि, नाम यदि यण स्यात् एकाच्त्वाभावात्, नाम एकाच्त्वं न लभ्येत तर्हि। एवं किल। लिटिधातोरनभ्यासस्य इति द्वित्वं न स्यात् इति भावः। यण यदि प्रवृत्तः तर्हि किं लप्स्यते? कृ ए इति खलु स्थितिः वर्तते। कृ ए, ऋवर्णस्य स्थाने रेफः इति आगतः। तर्हि रेफः यदि लब्धः तर्हि क्रे इति खलु लप्स्यते। वा न वा? तर्हि एकाच्त्वाभावः इति कुतः उच्यते? एकाच्तु तत्र वर्तते एव। लिटि परतः एकाच्त्वं न लभ्येत। लिटि परतः एकाच्त्वं खलु अपेक्षितम्। यण यदि जातः तर्हि तु लिटः अपि एकादेशे एव विलयः अभूत् खलु इति भावः। इत्येव विवक्षितं स्यात् इति चिन्तयामि। तत्त्वबोधिन्यां तावत् एतादृशः विषयः उक्तः स्यात् इति द्रष्टव्यम्। तत्त्वबोधिन्याम् अत्र सूत्रे महान् विचारः यद्यपि वर्तते, तथापि एकाच्त्वाभावविषयः यः बालमनोरमाकारेण उच्यमानः वर्तते, तत्र इत्थं सङ्गतिः कर्तव्या इति चिन्तयामि। नाम लिटि परतः एकाच्त्वं न लभ्यते, यतोहि लिटः तु तस्मिन्नेव विलयः सञ्जातः। आम्, परादिवद्भावः कृतः चेदपि एकाच्त्वं न लभ्यते। पूर्वान्तवद्भावः कृतः तदा चेत् कदाचित् एकाच्त्वं लभ्यते इति। परन्तु तथापि अत्र यण नापेक्षितः। द्वित्वं प्रबाध्य अयं यण अत्र प्रवर्तते, अतः द्वित्वं न स्यात् इति भावः। अतः एवं यणि प्राप्ते सति अत्र उपायः उच्यते। उपायः यः अस्ति तदर्थम् अग्रिमं सूत्रम् अत्र अस्माभिः भविष्यति पठनीयं। तच्च सूत्रं वर्तते एवं। कथं? द्विर्वचने ची इत्यस्ति।
द्विर्वचनं द्विर्वचने इति एकं पदं वर्तते सप्तम्यन्तं सप्तमीविभक्तेः एकवचनान्तं। ततः अचि इति द्वितीयं पदं भवति। तत्र द्विर्वचनम् इत्यस्य अर्थं कथयति पदस्य व्याख्याता। द्विः उच्यते येन तद्द्विर्वचनं। वस्तुतः व्याख्याता तु कथयन्नस्ति द्विः उच्यते येन परनिमित्तेन, नाम परः निमित्तं यस्य तत्परनिमित्तं तत् किं द्विर्वचनं। द्विः उच्यते येन परनिमित्तेन तद् द्विर्वचनं द्वित्वनिमित्तम् इति यावत् इति। कथयति अचित्यस्य विशेषणमिदं, नाम द्विर्वचने अचि, द्विर्वचने इति अचि इत्यस्य विशेषणं भवति इति भावः। एवं खलु, नाम द्विः उच्यते येन परनिमित्तेन। तर्हि परनिमित्तं नाम परनिमित्तं किम्? अच्। तद् अच् एव अत्र द्विर्वचनम् इत्यनेन विवक्षितं, नाम तस्य विशेषणम् इति वर्तते। अचि इति विशेष्यं द्विर्वचने इति तस्य विशेषणम् इति भावः, नाम द्विर्वचने अचि परतः इति भावः। विस्तरस्तु सूत्रार्थ नाम समग्रस्य सूत्रस्य अर्थस्य ज्ञानात् परम् अस्माकं स्फुटीभविष्यति भवतु। अग्रे कथयति अचः परस्मिन् इत्यतः अचः इति। यतोहि वयं पश्यन्तः स्मः प्रथमाध्यायस्य प्रथमपादस्य ऊनषष्टितमं सूत्रमिदं भवति। एवं किल, कथयति अचः परस्मिन् इत्यतः अचः इति स्थानिवदादेशः इत्यतः आदेशः इति। स्थानिवदादेशो नलविधौ इत्यतः आदेशः इति। नपदान्त इत्यतः नेत्यनुवर्तते। त्रिभ्यः अपि सूत्रेभ्यः एकैकस्य पदस्य अत्र स्वीकारः भवति। त्रीण्यपि सूत्राणि अस्माभिः पूर्वं विस्तरेण पठितानि वर्तन्ते। एवं खलु, नेति चानुवर्तते। अग्रे कथयति द्विर्वचन इत्यावर्तते। द्विर्वचने इत्यस्य आवर्तनं नाम वारद्वयम् अत्र तस्य पाठः क्रियते द्विर्वचने इत्यस्य पदस्य। कथयति एवञ्च द्वित्वे कर्तव्ये सति इत्यपि लभ्यते। आवर्तनेन द्वित्वे कर्तव्ये सति इति एतादृशः अर्थः अपि अत्र लभ्यते इति भावः। तदाह द्वित्वनिमित्ते अचि इत्यादिना सूत्रार्थः द्रष्टव्यः अधुना। किमुक्तं द्वित्वनिमित्ते अचि नाम द्वित्वस्य कृते अथवा द्वित्वस्य विधानस्य कृते निमित्तभूतः यः भवति अच्, तादृशे अचि परतः नाम तादृशः अच् यदा परतः भवति तदा द्वित्वनिमित्ते अचिपरे अचः आदेशः न स्यात्। नाम तादृशे अचिपरतः ततः पूर्वं विद्यमानः यः अच् तस्य अचः स्थाने यः कोऽपि आदेशः न भवति। कदा? द्वित्वे कर्तव्ये। द्वित्वं यदा कर्तव्यं भवति तदा एव इदं प्रवर्तते। एवं खलु, तादृशी स्थितिः नाम अस्य सर्वाणि निमित्तानि अस्माकं पुरतः सन्ति एव। कृ ए पश्यन्तु, सूत्रस्य सङ्गतिं तत्र कुर्वन्तु। द्वित्वनिमित्तः अचकः ए इत्यत्र वर्तते वा न वा? यतोहि लिटः निमित्तं कारणम् अस्ति खलु तत्, यतोहि लिड् रूपमेव तद्, परन्तु अच् अपि अस्ति। एवं खलु, द्वित्वनिमित्ते अचि परे अचः आदेशः न स्यात्। तस्मात् पूर्वं कः अच् अस्ति? कृ इत्यत्र ककारात् परतः विद्यमानः तत्र ऋवर्णः, तस्य आदेशः न स्यात्। कः आदेशः अस्ति प्राप्यमाणः? यण इति आदेशः प्राप्यमाणः अस्ति रेफत्वेन। न स्यात्, सः आदेशः न भवति। कदा? द्वित्वे कर्तव्ये। किञ्च अत्र द्वित्वं कर्तव्यम् अस्ति अतः। एवं खलु,
व्याख्याता कथयति द्वित्वे कर्तव्ये सति इत्युक्तेः कृते द्वित्वे चक्रे इत्यादौ यणादयो न भवन्ति इति। एवं खलु द्वित्वे कर्तव्ये सति इति अर्थः उक्तः खलु, द्वित्वे कर्तव्ये इति। तत्र मूले किञ्चित् पाठः नाम टङ्कणदोषः जातः वर्तते। द्वित्वे कर्तव्ये इति कर्तव्यं, तत्र एकारः स्थापनीयः। यदि भवतां पुस्तके सम्यक् अस्ति तर्हि क्लेशो नास्ति। व्याख्याता कथयति द्वित्वे कर्तव्ये सति इत्युक्तेः नाम इति उक्तिः उच्यते या तत्र द्विवचने इत्यस्य आवर्तनेन एतादृशी उक्तिः लभ्यते खलु। कृते द्वित्वे चक्रे इत्यादौ यणादयो भवन्ति नाम द्वित्वम् आदौ क्रियते तदनन्तरं तत्र यणादयः भवन्ति इति भावः। तदनन्तरं यणादिकं भवितुम् अर्हति। यणादीनि अन्यानि कार्याणि, आदिशब्देन अन्यानि कार्याणि अपि तानि अग्रे पठिष्यन्ते। अन्यथा तु न स्युः, नाम अन्यथा यणादीनि कार्याणि प्रकृते न स्युः, नाम आदौ द्वित्वं तदनन्तरं यणादयः न प्रवर्तेरन्। कथयति द्वित्वनिमित्तस्य अचः सत्वात्। एवं खलु नाम द्वित्वनिमित्तं यः भवति अच् तस्मिन् सति नाम सः अच् द्वित्वनिमित्तकः एव स्यात्, न तु द्वित्वातिरिक्तं यत् कार्यं वर्तते यणादिकं तन्निमित्तम् अपि तन्निमित्तभूतं सः अच् निमित्तभूतः स्यात् इति विवक्षा अस्ति अत्र। क्व द्वित्वनिमित्तस्य अचः सत्वात्। तस्य अचः द्वित्वार्थम् एव तत्र प्रयोजनं स्यात्, न तु तद्भिन्नानि अन्यानि कार्याणि सन्ति यणादीनि, तदर्थम् अपि सः परतः यः अच् वर्तते तत् कारणभूतः स्यात्। नाम आदौ द्वित्वं भवति, तदनन्तरं नाम द्वित्वानन्तरम् अभ्यासकार्यादिकं यद् वर्तते ततः परम् अत्र पुनः यणादिकं भवितुम् अर्हति इति भावः। तादृशः च अयम् अर्थः द्वित्वे कर्तव्ये इत्यनेन लभ्यते। नाम द्वित्वनिमित्ते अचि परतः अचः आदेशः न भवति, द्वित्वे कर्तव्ये। द्वित्वं तु यदा कृतं तदनन्तरं पुनः द्वित्वविषयः नास्ति, अतः यणादीनि कार्याणि सम्भवन्ति। नाम द्वित्वानन्तरं चक्र ए इति खलु स्थितिः लभ्यते। चक्र ए इत्यवस्थायां चक्र इत्यत्र विद्यमानस्य ऋवर्णस्य स्थाने यणरेफः लभ्यते, चक्रे इति आयाति इति भावः, नाम इति अर्थः तत्र उपलभ्यते इत्यर्थः। एवं खलु तच्च इतोपि स्फुटं भविष्यति यदा अस्माभिः एदहं चक्रे इत्यत्र पुनः नाम द्वित्वादिकं विधाय सर्वापि प्रक्रिया अत्र यदा वक्ष्यते। यतोहि अत्र अन्यापि प्रक्रिया काचित् वक्तव्या वर्तते। सद्यः एदहं चक्रे नाम एदहं चक्रे इत्यत्र चक्रे इति एतावान् भागः इतोपि न सिद्धः वर्तते इति भावः। सम्यक् ततः कथयति द्वित्वनिमित्ते इति किम् इत्युच्यते। द्वित्वनिमित्ते अचिपरे इति खलु उक्तम्। एतादृशः अर्थः कुतः उच्यते, किमर्थं तदुच्यते? नाम स्पष्टम् अस्ति, द्वित्वनिमित्तम् अच् यः वर्तते अथवा यः अच् परतः वर्तते सः द्वित्वनिमित्तभूतः यदि नास्ति तर्हि द्विर्वचने चिति निषेधः न प्रवर्त्स्यति। परन्तु तत् स्थलं किं तद् द्रष्टव्यम् अस्ति। तदर्थं तत्र उदाहरति दुद्यूषति इति। तस्य च विषये वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते।
अत्रैव मङ्गलं कुर्मः मुनित्रयन् नमस्कृत्य लोक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते श्रौत्रार्हन्ति च निर्गुण्यैर्महर्षिभिरहर्ति बन्धोष्टूयमानोऽप्यगुणो विभुर्विजयते तरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः एवञ्च भुवादिप्रकरणस्यास्य 38तमः पाठः एषः अस्माकं क्रमे सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।